पतये नमः श्री महासरस्वते नमः श्री गुरुभ्यो नमः हरि इमां देवा देवा इमां वाचम् इमां वाचम् वाचमिमामिमां वाचमभ्यभिवाचमिमामिमां वाचमभि वाचमभ्यभिवाचम् वाचमभिविश्वे विश्वेभिवाचम् वाचमभिविश्वे अभिविश्वे विश्वेभ्यभिविश्वे गृणन्तो गृणन्तो विश्वेभ्यभिविश्वे गृणन्तः विश्वे गृणन्तो गृणन्तो विश्वे विश्वे गृणन्तः सत्यासत्य गृणन्तो विश्वे विश्वे गृणन्तः सत्या गृणन्त आसत्या सत्य गृणन्त गृणन्त आसत्यास्मिन्नस्मिन्नासत्य गृणन्त गृणन्त आसत्यास्मिन् आसत्यास्मिन्नस्मिन्नासत्यासत्यास्मिन् बर्हिषि बर्हिष्यस्मिन्नासत्यासत्यास्मिन् बर्हिषि आसत्ये बर्हिषि बर्हिष्यस्मिन्नस्मिन् बर्हिषि मादयध्वं मादयध्वं बर्हिष्यस्मिन्नस्मिन् बर्हिषि मादयध्वं बर्हिषि मादयध्वं मादयध्वं बर्हिषि बर्हिषि मादयध्वमग्नेर्मादयध्वं बर्हिषि बर्हिषि मादयध्वमग्ने मादयध्वमग्नेरग्नेर्मादयध्वं मादयध्वमग्नेर्वां वामग्नेर्मादयध्वं मादयध्वमग्नेर्वां अग्नेर्वां वामग्नेरग्नेर्वामपन्नगृहस्यापन्नगृहस्य वामग्नेरग्नेर्वामपन्नगृहस्य वामपन्नगृहस्यापन्नगृहस्य वामपन्नगृहस्य सदसि सदस्य पन्नगृहस्य वामपन्नगृहस्य सदसि अपन्नगृहस्य सदसि सदस्य पन्नगृहस्यापन्नगृहस्य सदसि सादयामि सादयामि सदस्य पन्नगृहस्यापन्नगृहस्य सदसि सादयामि सदसि सादयामि सादयामि सदसि सदसि सादयामि सुम्नाय सुम्नाय सादयामि सदसि सदसि सादयामि सुम्नाय सादयामि सुम्नाय सुम्नाय सादयामि सादयामि सुम्नाय सुम्निने सुम्निने सुम्नाय सादयामि सादयामि सुम्नाय सुम्निने सुम्नाय सुम्निने सुम्निने सुम्नाय सुम्नाय सुम्निने सुम्ने सुम्ने सुम्निने सुम्नाय सुम्नाय सुम्निने सुम्ने सुम्निने सुम्ने सुम्ने सुम्निने सुम्निने सुम्ने
नो अशीत नो अनर्थायो दर्थायो जीतत नो पाहि पाच्य जीतत नो अनर्थायो दर्थायो जीतत नो पाहि अनर्थायो सुषदा
ప్రతిధ్వనితో ప్రాంగణాన్ని సుసంపన్నం చేసిన వేద పండితులకు